श्रीहनुमत्ताण्डवस्तोत्रं कृताञ्जलिपुटं रम्यं रामदूतमनुत्तमं वानराणां प्रधानञ्च ताण्डवे शम्भुवल्लभं हनुमन्तञ्च देवेन्द्रं गन्धर्वमनुरक्तं विशेषं भक्तमक्षोभ्यं ताण्डवे शम्भुवल्लभं वायुपुत्रं महावीरं वानराणां विक्रान्तं सर्वकार्यार्थसिद्ध्यर्थं ताण्डवे शम्भुवल्लभं प्रसन्नाञ्जनेयं श्रीरामदूतं शम्भुवल्लभं ताण्डवे शम्भुवल्लभं विस्तीर्णं विभुं विश्वरूपं विक्रान्तं वज्रदेहं हनुमन्तं ताण्डवे शम्भुवल्लभं सुवर्णवर्णं च सुवर्णकान्तं ताण्डवे शम्भुवल्लभं हनुमन्तं ज्ञानानन्दं च ज्ञानरूपं ज्ञानगम्यं ताण्डवे शम्भुवल्लभं हनुमन्तं सर्वलोकशरण्यं सर्वज्ञं ताण्डवे शम्भुवल्लभं हनुमन्तं ताण्डवे शम्भुवल्लभं सूर्यपुत्रं च सूर्यतेजं सूर्यकान्तं ताण्डवे शम्भुवल्लभं हनुमन्तं महाबलं महावीरं महारूपं ताण्डवे शम्भुवल्लभं हनुमन्तं रामदूतं च रामभक्तं रामप्रियं ताण्डवे शम्भुवल्लभं हनुमन्तं सर्वपापहरं सर्वसौख्यकरं ताण्डवे शम्भुवल्लभं हनुमन्तं सीतासमेतं च रामचन्द्रं ताण्डवे शम्भुवल्लभं हनुमन्तं लङ्कादाहं च लङ्कादहनं ताण्डवे शम्भुवल्लभं हनुमन्तं सर्वरक्षकं सर्वदा रक्षमानं ताण्डवे शम्भुवल्लभं हनुमन्तं हनुमत्ताण्डवस्तोत्रं यः पठेत् तस्य सर्वसिद्धिर्भवति इति श्रीहनुमत्ताण्डवस्तोत्रं सम्पूर्णम्।